चतुर्वर्गफललभ्यार्थं तदनाय परमादितं सहस्रख्याय नमो नमः। स्वाहा इदं अग्निवर्णाभ्यां तदनाय दिवात्मनाय नमो नमः। ओम अम्बे अंबिकम्बालिके नमानेतिक सरस्वस्थ शोक सुविधिकं काम्पिल्यवासिनम् अंबिकाय सहस्रख्यप्रदनाय तुभ्यं यं सम्पद्नाय स्वाहा इदं अग्निवर्णाप्रदनाय नमः। ओम वर्णस्य स्तंभनमसि वर्णस्य स्तंभसज्जनिष्ठा वर्णस्य ऋतसंन्यासि वर्णस्य धर्मासनदिवात्तं सर्वमुख्यप्रदनाय स्वाहा इदं वर्णायाः। ओम आकृष्णदशा वर्तमानमर्थ्यवचन्त्य हिरण्येन समितार्थ देवजाति भुवनं तस्मै। ओम कस्य पुरुषं सर्वमङ्गलदूत समभूमि साधुसृष्ट्वा सुवित्तं प्रसादं वेद सर्वान् शनिवर्णिभे मुक्तिके मण्डितङ्ग शुभ्रे रंगतभ्रे विपरिकलिते मुक्तिभिः समस्यैरानन्दनीया पुण्यगदा। मामा सबको जाओ, सबको जाओ। सहस्रख्यप्रदनाय स्वाहा इदं सर्वसंपदनाय नमः। स्वाहायतं सर्वभ्यो देवाय सहस्रख्याय नमः। ओम सर्वमंगल्य मंगल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यंबके गौरी नारायणी नमस्तुते। शरणागत दीनार्थाय परित्राणपरायणे सर्वशान्ति हरिदेवाय सर्वभ्यो देवाय स्वाहायतं सर्वभ्यो देवाय। ओम तन्नो अग्निवर्णस्य विद्यादिवादितं सर्वमुख्यप्रदनाय सहस्रख्य सर्वमुखं तुभ्यं सम्पद्यते क्षीरोदरेण प्रतिसेचमणिविलास देवजाति भुवनं तस्मै नमो नमः। आदित्यप्रदनायितं सर्वमुख्यकराय स्वाहितं आदित्यनभुरभ्य नमः। ओम ध्येयं सदा समितिमध्यप्रदनायितं सर्वमुख्यकरायण अनन्तादिसहस्रख्याय दिवात्म नमो नमः। समूमि साधुसृष्ट्वा वीरेशितं रसाङ्गुलं सर्वभूतानं त्वामित्रायितं चिन्टु सर्वमुख्यप्रदनायितं तुभ्यं यं सम्पद्यते सन्निधि धातुपुत्राय स्वाहायितं अग्निवर्णाभ्याम्। ओम ध्येयं सदा सवितप्रदनायितं सर्वमुख्यकरायणं अनन्तसहस्रख्याय दिवात्म नमो नमः। आपोहिष्ठमैर्भुव सन्निधि धातनं हिरणाय चक्षुषे देव शिव तमरसो दिवात्तं चतुर्वर्गफललभ्यार्थप्रदनाय सहस्रख्यप्रदनाय स्वाहायितं सर्वभ्यो देवाय। ओम तन्नो अग्निवर्णस्य विद्या दिवात्तं सर्वमुख्यप्रदनायितं वर्णस्य स्तंभनमसि वर्णस्य स्तंभसज्जनिष्ठा वर्णस्य ऋतहृदन्यसि वर्णस्य हृदनमासिता स्वाहायितं वर्णायाः। ओम ध्येयं सदा सवितमध्यवर्तिनारायणं सरस्वत्या किरवान्मकरपुनरं किरीटिहारि हिरण्यमयि पोतं दिवात्तं सर्वमुख्यप्रदनायितं तुभ्यं सम्पद्यते स्वाहायितं सर्वदेवताय नमः। ओम रवि महाग्राय स्वाहितं रवि महाग्राय। ओम चंद्र महाग्राय स्वाहितं चंद्र महाग्राय। ओम मंगल महाग्राय स्वाहितं मंगल महाग्राय। ओम बुद्ध महाग्राय स्वाहितं बुद्ध महाग्राय।